श्री अट्टालसुन्दराष्टकम् विक्रमपाण्ड्य उवाच कल्याणाचलकोदण्ड कान्तदोदण्डमण्डितम् कबलीकृतसंसारम् कलयेट्टालसुन्दरम् कालकूटप्रभाजल कलङ्कीकृतकन्धरम् कलाधरम् कलामौलिम् कलयेट्टालसुन्दरम् कालकालम् कलातीतम् कलावन्तम् च निष्कलम् कमलापति संस्तुत्यम् कलयेट्टालसुन्दरम् कान्तार्धम् कमनीयाङ्गम् करुणाव्रतसागरम् कलिकल्मषदोषघ्नम् कलयेट्टालसुन्दरम् कदम्बकाननाधीशम् काङ्क्षितार्थसुरद्रुमम् कामशासनमीशानम् कलयेट्टालसुन्दरम् सृष्टानि मायया येन ब्रह्माण्डानि बहूनि च रक्षितानि हतान्यन्ते कलयेट्टालसुन्दरम् सभक्तजनसन्ताप पापापद्भङ्गतत्परम् कारणम् सर्वजगताम् कलयेट्टालसुन्दरम् कुलशेखरवंशोत्थ भूपानां कुलदैवतम् परिपूर्णं चिदानन्दम् कलयेट्टालसुन्दरम् अट्टालवीरश्रीशम्भो रष्टकम्बरमिष्टदम् पठतां शृण्वतां सद्यस्तनोतु परमां श्रियम् इति श्री अट्टालसुन्दराष्टकम् सम्पूर्णम्।